श्री क्षेत्र देवताभिः कृतं विष्णु स्तोत्रम्। क्षेत्र देवता ऊचुः त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाध्यक्ष स्तवं शरीरस्य धावतः अहंकारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थ स्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवता देव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाध्यक्ष स्तवं शरीरस्य धावतः अहंकारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थ स्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवता देव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाध्यक्ष स्तवं शरीरस्य धावतः अहंकारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थ स्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवता देव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाध्यक्ष स्तवं शरीरस्य धावतः अहंकारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थ स्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवता देव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाध्यक्ष स्तवं शरीरस्य धावतः अहंकारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थ स्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवता देव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाध्यक्ष स्तवं शरीरस्य धावतः अहंकारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थ स्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवता देव
त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाध्यक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवता देव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाध्यक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवता देव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाध्यक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवता देव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाध्यक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवता देव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाध्यक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवता देव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाध्यक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु
त्वयक्तम् अस्माभिरेव च तत्परं भवतादेव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाधक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवतादेव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाधक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवतादेव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाधक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवतादेव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाधक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवतादेव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाधक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवतादेव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाधक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति
एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवतादेव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाधक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवतादेव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाधक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवतादेव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते त्वं गिरिस्त्वं तथा प्राणस्त्वं पानः सरस्वती त्वमाकाशं धनाधक्ष स्तवं शरीरस्य धावतः अहङ्कारो भवान् देव त्वमादित्यो अष्टको गणः त्वं माया पृथिवी दुर्गा त्वं दिशस्त्वं मरुत्पतिः त्वं विष्णुस्त्वं तथा धर्मस्त्वं जिष्णुस्त्वं पराजितः अक्षरार्थस्वरूपेण परमेश्वर संगितः अस्माभिर्पयातस्तु कथमेतद्भविष्यति एवमत्र शरीरं तु त्वयक्तम् अस्माभिरेव च तत्परं भवतादेव त्वदस्तं प्रपाल्यते स्थानभङ्गो ननः कार्यः स्वयं सृष्ट्वा प्रजापते इति श्री वराह पुराणे सप्तदशाध्यायान्तर्गतं क्षेत्रदेवताभिः कृतं विष्णुस्तोत्रं श्रीनारायणार्पणमस्तु। ओम श्री नारायणाय नमः।